गर्वं स्थूलतनुं गजेन्द्रवदनं लम्बोदरं सुन्दरम् प्रस्यन्दन्मदगन्धलुब्धमधुपव्यालोलगण्डस्थलम् दन्ताघातविदारितारिरुधिरैः सिन्दूरशोभाकरम् वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदं कामदम् कामधेनोः समुद्भूतं देवर्षिपितृतृप्तिदं पयो ददामि देवेश स्नानार्थं प्रतिगृह्यताम् सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। पयस्नानं समर्पयामि। पयस्नानान्तरेण शुद्धोदकस्नानं समर्पयामि। चन्द्रमण्डलसङ्काशं सर्वदेवप्रियं दधि स्नानार्थं ते मया दत्तं प्रीत्यर्थं प्रतिगृह्यताम् सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। दधिस्नानं समर्पयामि। दधिस्नानान्तरेण शुद्धोदकस्नानं समर्पयामि। आज्यं सुराणामाहारम् आज्यं यज्ञे प्रतिष्ठितम् आज्यं पवित्रं परमं स्नानार्थं प्रतिगृह्यताम् सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। घृतस्नानं समर्पयामि। घृतस्नानान्तरेण शुद्धोदकस्नानं समर्पयामि। सर्वौषधिसमुत्पन्नं पीयूषसदृशं मधु स्नानार्थं ते प्रयच्छामि गृहाण परमेश्वर सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। मधुस्नानं समर्पयामि। मधुस्नानान्तरेण शुद्धोदकस्नानं समर्पयामि। इक्षुदण्डसमुद्भूत दिव्यशर्करया हरिं स्नापयामि सदा भक्त्या प्रीतो भव सुरेश्वर सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। शर्करास्नानं समर्पयामि। शर्करास्नानान्तरेण शुद्धोदकस्नानं समर्पयामि। कर्पूरैलासमायुक्तं सुगन्धिद्रव्यसंयुतं गन्धोदकं मया दत्तं स्नानार्थं प्रतिगृह्यताम् सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। गन्धोदकस्नानं समर्पयामि। गन्धोदकस्नानान्तरेण शुद्धोदकस्नानं समर्पयामि।